चरन् वै मधु विन्दति चरन् स्वादुमुम्बरम्। सूर्यस्य पश्य श्रेमाणं यो न तन्द्रयते चरंश्चरैवेति। संचरण संप्रेरकं मंत्रं समाश्रित्य संचरणशीलाः समीक्षकाः वार्तावल्याः नूतने एतस्मिन् अंके अभिनन्दन संवलितम् अभिस्वीकुर्वन्तु मदीयम् अभिवन्दनम्। अहमस्मि लता वशिष्ठः। आदशवर्षेभ्यः प्रसार्यमाणं वार्तावली कार्यक्रमं स्नेहभावेन अवलोकयद्भ्यः प्रियदर्शकेभ्यः ममापि अस्तु सहृदयं नमनम्। अहमपि अस्मि अत्र उपस्थितः गवीशद्विवेदी। विविध ज्ञान विज्ञान समादृतं जीवन पद्धति स्वरूपमस्ति संस्कृतं, यत्र सकलमपि शास्त्रं वस्तुतः श्रमपूर्वकं संचरणार्थमेव समभिप्रेरयति। सम्यक् सम्भाषते। एतदेव कथनं पुष्टीकरोति अद्यतनः वार्तावल्याः सुभाषिताख्यः आरम्भिकः प्रभागः अपि। शृण्वन्तु तावत् सुभाषितम्। यथैकेन न हस्तेन तालिका संप्रपद्यते तथोद्यम परित्यक्तं न फलं कर्मणः स्मृतम्। जिस प्रकार एक हाथ से ताली नहीं बजती, उसी प्रकार नवाचार में बिना प्रयास के सफलता संभव नहीं होती। प्रतिभा तभी फलित होती है जब उसे परिश्रम और निरंतर कर्म का साथ मिलता रहे। Just as a clap cannot be made with one hand, success in innovation is not possible without effort. Talent bears fruit only when it is supported by hard work and continuous action. सुभाषितानि तु सदैव सर्वत्र चैव अस्माकं कार्यक्रमे प्रापयन्ति विशेषतः प्रतिष्ठाम्। प्रतिष्ठां तु प्राप्नोति अस्मदीया वार्तावली साप्ताहिक वार्ता प्रस्तुति द्वारा अपि। समुचितमेव। प्रस्तुमः तावत् जगता सम्बद्धम् एतत् साप्ताहिकं प्रवाहि वार्ताक्रमम् अत्र। तमिलनाडुराज्ये विधानसभा निर्वाचनम् अथ पश्चिमबङ्गालराज्ये विधानसभा निर्वाचनस्य प्रथमचरणात्मकं मतदानं सम्पन्नम्। तावत् पश्चिमबङ्गालराज्ये द्वितीयचरणात्मकं मतदानम् अभिलक्ष्य सकलैः अपि दलैः सर्वशक्त्या समाचर्यते प्रचारः। प्रधानमंत्री नरेंद्र मोदी पश्चिम बंगाल राज्ये स्वामी विवेकानंद स्थापितम् आध्यात्मिकतायै भव्य वास्तुकलायै च विश्व प्रसिद्धं बेलूर मठम् उपेत्य स्वामी रामकृष्ण परमहंस वर्याय स्वामी विवेकानंद वर्याय च श्रद्धासुमनांसि अर्पितवान्। सहैव असौ तत्र अमिलत् धर्मगुरून् अपि। प्रधानमंत्री नरेंद्र मोदी अथ दक्षिण कोरिया देशस्य राष्ट्रपतिः ली जे म्यूंग इत्येषः बिजनेस लीडर्स डायलॉग इत्याख्ये वाणिज्यिक नेतॄणां संवादपरे सम्मेलने भागं गृहीतवन्तौ। नवदिल्ल्यां समनुष्ठिते एतस्मिन् सम्मेलने देशयोः शीर्ष समवायानां मुख्य कार्यपालकाधिकारिणः सम्मिलिताः अभवन्। हडसन इति संस्थानेन वाशिंगटन डीसी इत्यत्र आयोजिते न्यू इंडिया कॉन्फ्रेंस अर्थात् नव भारत सम्मेलने अधिवैश्विक मञ्चं भारतस्य वर्धमान भूमिकाम् आश्रित्य मन्थनम् अभवत्। सम्मेलनस्य उद्देश्यं प्रधानमन्त्रिणः मोदिनः नेतृत्वे विश्वे समाचर्यमाणं वैश्विक शान्तिपरं विचारणम् आसीत्। नवदिल्ल्यां संस्कृत भारत्याः केन्द्रीय कार्यालय भवनस्य प्रणव इत्याख्यस्य संविधानम् उद्घाटनं जातम्। उद्घाटन समारोहे सरसंघचालकं डॉक्टर मोहन भागवतं समेत्य अनेके गणमान्याः तत्र उपस्थिताः आसन्। आध्यात्मिकोर्जायाः केन्द्रभूतयोः केदारनाथ बद्रीनाथ धाम्नोः द्वाराणि मन्त्रोच्चार पुरस्सरं विधिविधानेन उद्घाटितं गतानि। श्रद्धालवस्तावत् पवित्रधाम्नोः अथ मन्दिर परिसरं निकषा स्थितानां प्राचीनमठमन्दिराणां दर्शनम् आगामि षण्मासान् यावत् कर्तुं प्रभविष्यन्ति। प्रवाहि वार्ताभिः स्पष्टं प्रकाशितं भवति यत् संस्कृतस्य प्रचारः विभिन्नेषु स्थलेषु सविशेषम् अस्ति जायमानः। समुचितम् इति तु वयं जानीमः, परं दर्शकाः अपि अत्र विषये नूनं हि सूचनीयाः। अवश्यं। दर्शकाः किं जानन्ति भवन्तः यत् देशे बहवः संस्कृतग्रामाः सन्ति? तेषु एव ग्रामेषु संस्कृतग्रामविशेषेण सम्बद्धः अस्ति अद्यतनः वृत्तविशेषः एषः।
संस्कृतं भाषामात्रं न अपितु जीवनपद्धतिः एव, या हि भारतीयसंस्कृतेः अवगमनार्थं भवति माध्यमरूपा। एतस्याः भाषायाः माध्यमेन अनेके जिज्ञासवः भारतीयां संस्कृतिम् अवगच्छन्ति। इयं हि भाषा व्यवहारभाषारूपेण अपि भारते अनेकेषु ग्रामेषु उपयुज्यते। संस्कृतभारतीसङ्घटनस्य प्रयासेन वस्तुतः एषा संकल्पना प्रत्यक्षतया परोक्षतया वा पूर्णतां याति। असमराज्यस्य बराकोपत्यकायाः करीमगंज जनपदस्य रामकृष्णनगरनिर्वाचनक्षेत्रे स्थितः अस्ति आणीपुर बस्ती इत्याख्यः लघुसंस्कृतग्रामः, यत्र संवादार्थम् उपयुज्यमानं भवति संस्कृतम्। एतस्मिन् ग्रामे दैनिकव्यवहारे दूरभाषादिसंवादक्रमे संस्कृतं संरक्षितं लोकप्रियं च कर्तुं प्रयासाः जायन्ते। किमुक्तवान्? तो इदानीं वदतु ते आगतवन्तः मम गृहे आगमनार्थम्। आणीपुर बस्ती इत्याख्ये एतस्मिन् ग्रामे अधिकाधिकाः निवासिनः संस्कृतेन संवादं कर्तुं समर्थाः सन्ति। आदानप्रदानक्रमः भवेत्, क्रयविक्रयक्रमः वा, विविधप्रक्रमेषु संस्कृतम् अभ्यस्तुं सदा प्रयत्नशीलाः भवन्ति एते ग्रामवासिनः, संस्कृतशिक्षार्थिनः च। भाषायाः उपयोगः अधिकाधिकः स्यात्, तदर्थं विविधवस्तूनां संस्कृतनामानि तत्र तत्र संश्लिष्टानि सन्ति। नूनं विद्यालयैः अपि एतस्मिन् कार्ये सहयोगः क्रियमाणः। संस्कृतभाषिणः छात्राः विद्यालये संस्कृतम् अधीत्य कुटुम्बेषु संस्कृतं सङ्क्रान्तं कुर्वन्ति। विद्यालये संस्कृतशिबिराणां प्रभावेण विविधमतावलम्बिनः अपि संस्कृतं पठन्ति। छात्राः तत्र सस्वरं श्लोकानां, संस्कृतगीतानां च उच्चारणं कुर्वन्ति। संस्कृतं लोकप्रियं कर्तुं भारतस्य ऐशान्यदिशि स्थितेन ग्रामविशेषेण महत्त्वपूर्णा भूमिका निर्व्यूढा अस्ति। प्रायः 10 वर्षेभ्यः पूर्वं समारब्धः संस्कृतग्रामपरः एषः सङ्कल्पः नित्यं दृढतरः स्यात्, अथ भारते संस्कृतग्रामाणां संख्या नित्यं वृद्धिमाप्नुयात् इति अस्ति नः कामना। गवीश द्विवेदी वार्तावलीवृत्तं डीडी न्यूज़। एक प्रकार से पीएम जय अब गरीबों की जय बन गई है। देश हो रहा है आयुष्मान, मुफ्त उपचार मिल रहा, अब कोई लाचार ना रहा, जन जन का हो रहा कल्याण। गरीबों की शान ये है स्वास्थ्य का वरदान। आयुष्मान आयुष्मान देश हो रहा। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना के तहत करोड़ों लोग बने हैं 5 लाख रुपए के मुफ्त इलाज के हकदार। तो आप भी आज ही आयुष्मान ऐप डाउनलोड करें और आयुष्मान कार्ड बनाएं। अधिक जानकारी के लिए 14555 पर कॉल करें। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। थिक थिक है, स्मूथ स्मूथ है, कौन सा है ये दही? आमूल मस्ती। जितना टेस्टी है उतना हेल्दी है, सब कहे यही सही दही। आमूल मस्ती। ऐसे ही खाया या डिश पकाया, जो भी बनाया उसको पचाया, सबसे बेस्ट ये दही। हेल्दी, टेस्टी और थिक दही, अमूल मस्ती दही, हर घर में घुल जाए, हर दिल में जम जाए। सबसे बेस्ट ये दही। गोल्डी छोले मसाले जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। दर्शकाः, कार्यक्रमे अधुना साक्षात्कारक्रमं प्रति सरामः वयं, यत्र विशेषतः ईरान देशे भारतीय संस्कृतेः प्रसाराय संलग्नः अतिथिविशेषः एकः अस्ति अस्माभिः समाहूतः। वीक्षकाः, अद्यतनः अस्माकम् अतिथिविशेषः अस्ति
ईरान देशे सञ्चाल्यमानस्य स्वामी विवेकानंद सांस्कृतिक केन्द्रस्य निदेशकः प्रोफेसर बलराम शुक्लः। महोदय स्वागतं, नमस्कारः। धन्यवादाः, नमस्कारः भवद्भ्यः सर्वेभ्योऽपि दर्शकेभ्यः। महोदय, वस्तुतः ईरान् शब्दस्य यः विकासः अस्ति सः तावत् एवमुच्यते यत् आर्यान अथ नाम कथञ्चित् आर्यशब्देन एव एतस्य शब्दस्य विकासः ईरान् शब्दस्य एवमुच्यते। संस्कृतवाङ्मये के प्रसङ्गाः तथा नाम वर्णिताः सन्ति। अथ यथा प्रसिद्धा सूक्तिः अपि अस्ति यत् सप्तद्वीपा वसुमती। मन्ये आधुनिकः ईरान् देशः एव शाकद्वीपम् इति। वस्तुतः ईरान् शब्दः यः वर्तते सः आर्याणाम् इत्यस्य अपभ्रंशः। यः संस्कृतं जानाति, प्राकृतं च जानाति, सः सम्यक् एतत् नियमम् एतं जानाति यत् आर्याणाम् इति आयरान् इति भूत्वा ईरान्। वस्तुतः आर्यशब्दस्य षष्ठी विभक्तेः बहुवचनस्य रूपमेव, अपभ्रंशभूतं रूपमेव ईरान् रूपम्, ईरान् शब्दः। अस्माकं यत् तेषाम् अवेस्ता ग्रन्थः यः वर्तते, धार्मिकः ग्रन्थः, तत्र आर्याणां वयेज् इति कथितम्। आर्यान् वयेज् यानी आर्याणां वर्तः। यथा आर्यावर्त शब्दः अस्माभिः स्वदेशस्य कृते उपयुज्यते, तथैव आर्याणां वयेज् इत्यस्य कृते आर्याणाम् इति सञ्जातं, ततः परम् ईरान् इति सञ्जातम्। अथ च अवेस्ता ग्रन्थे एव 16 भूमयः परिगणिताः सन्ति, याः भूमयः आर्यैः कृतवसतयः आसन्। तासु भूमिषु एतत् शाकद्वीपः, सगिस्तान् अपि आसीत्, पार्सदेशोऽपि आसीत्, अथ च हप्त हैन्दवमपि आसीत्। अस्माकं देशोऽपि आर्यदेशत्वेन परिगणितः वर्तते तत्र अवेस्तायां। तत्र शकस्थानं यत् भवता उक्तं शाकद्वीपम्, अधुनातनं सीस्तान् बलूचिस्तान् एकं प्रान्तमस्ति ईरान् देशे, सीस्तान् प्रान्तं, सीस्तान् बलूचिस्तान् प्रान्तं। तत् सीस्तान् एव वस्तुतः शकस्थान् अस्ति। अस्तु, सगस्थानं सञ्जातं, सजिस्तानं सञ्जातं, ततः परं सीस्तानम् अधुना सीस्तान् रूपेण वर्तते। अस्तु, ईरान् देशे एव ईरान् देशे वर्तते। एवमस्ति, भूगोलाः परिवर्तन्ते, भौगोलिकक्षेत्राणि परिवर्तन्ते। बहवः प्रदेशाः ईरानतः बहिः अपि वर्तन्ते। यथा बलूचिस्तान् पाकिस्तान देशे अपि वर्तते, ईरान् देशे अपि वर्तते। एवमेव सीस्तानमपि, एवमपि बहवः आर्यप्रदेशाः तत्र मध्यपूर्वे सन्ति, यथा तुर्कमेनिस्तान देशे अथवा ताजिकिस्तान देशे। वस्तुतः अफगानिस्तानं वस्तुतः अफगान शब्दः एव आर्य शब्दः। हरियाणा शब्दः वयं हरि शब्देन योजयामः, परन्तु तथा न, अरियाणा अस्ति, आर्याना, तदेव ईरानम् अत्र आर्याना, अरियाणा। यदि भवान् गत्वा हरियाणा ग्रामे गत्वा कञ्चित् पृच्छतु, ते हरियाणां न वदन्ति, अरियाणां वदन्ति अधुनापि, यदि सम्यक् वदति, सम्यक् निभालयति। तर्हि एवं विधाः एव संस्कृतपारसिक शब्दगताः सम्बन्धाः ये सन्ति, तेषां गूढं तत्त्वम् इतोपि प्रासङ्गिकं किमपि इतिहासादीनाम् आधारं स्वीकृत्य भवान् प्रतिपादयेत् तर्हि। संस्कृतपारसिकभाषयोः व्यतिकरः तथा वर्तते, तावान् वर्तते यत् उभयोः ज्ञानं विना एकस्य ज्ञानं असम्भवमेव अस्ति। तात्विकं ज्ञानम् असम्भवम्। अथ च पारसीकभाषायाः प्राचीनरूपाणि यानि आसन्, तानि तु संस्कृतेन भूयसा सम्बद्धानि, घनिष्ठं सम्बद्धानि वर्तन्ते। परन्तु अधुनापि या पारसीकभाषा अस्ति, यद्यपि अरबी भाषया अत्यन्तं व्यतिकीर्णा अस्ति, मिश्रिता अस्ति, तथापि
तस्यां भाषायाम् अर्थात् आधुनिकपारसीकभाषायामपि अस्माकं वैदिकभाषायाः वैशिष्ट्यानि उपलभ्यन्ते। अत्यन्तम् आश्चर्यस्य विषयः एषः। अथ च अस्माकं संस्कृत कक्षायाम् ईरानीजनाः यदा एतत् जानन्ति तर्हि तेषां संस्कृतं प्रति प्रीतिः, भारतं प्रति प्रीतिः अत्यन्तं वर्धते। तर्हि संस्कृते क्षेत्रश्चन्द्र चट्टोपाध्यायः स्फुटं ब्रवीति। सः भाषाविद् आसीत्, वेदविद् आसीत्। सः कथयति यावत् पर्यन्तं भवान् पारसीकभाषा ईरानीयभाषाः न जानाति तावत् पर्यन्तं वैदिकभाषां सम्यक् ज्ञातुं न शक्नोति। एकम् उदाहरणम् अहं वदामि। यथा वयं हन्ति घ्नतः घ्नन्ति कथयामः, परन्तु वेदे भवान् जानाति हन्ति इत्यस्य स्थाने हनति अपि आसीत्। हनति, तद् हनति अधुनापि फार्सी भाषायां जनद् इति रूपेण वर्तते। एवमपि हरति, हरति भवान् जानाति वेदे भरति अस्ति। आभर यानी आहर। एवम् अस्तु। भरः तत्र बर इति रूपेण वर्तते, अत्र हर इति रूपेण अस्ति। बकारः नष्टः, अत्र हकारः नष्टः तत्र। अस्तु एवं। तत्र बरत् मी बरद मसलन दिलबर श्रुतं स्यात् उर्दू भाषायां। दिलबर यानी मनोहर। हर बर तत्र हर वर्तते। मनः हरति, दिल इति मनः पर्यायभूतः। एवं शब्दः वस्तुतः नूनं चित्ताकर्षकः। सहस्राधिकाः शब्दाः वर्तन्ते, भूयांसः शब्दाः वर्तन्ते। पारसीकभाषायां ये शब्दाः तुर्कमूलाः न सन्ति, आरव्यमूलाः न सन्ति, ते सर्वेपि शब्दाः संस्कृतमूलाः सन्ति अथवा संस्कृतेन सह सममूलाः सन्ति। अगणितशब्दाः तथा वर्तन्ते। वस्तुतः अनुवादादीनाम् इतिहासक्रमं यदि समीक्षामहे तर्हि तत्र अनेके ग्रन्थाः नाम तत्र परिगणयितुं शक्याः। तथापि विशिष्य केचन ग्रन्थाः यथा संस्कृतभाषातः पारसीकभाषायाम् अनुदिताः अथवा पारसीकभाषातः संस्कृतभाषायाम् अनुदिताः, तेषां विशिष्टानां ग्रन्थानाम् अत्र नामपुरस्सरं ख्यापनम् अत्र भवान् कर्तुं शक्नुयात्। सत्यं, बहु सुन्दरो विषयः प्रक्रान्तः भवता। पञ्चतन्त्रादारभ्य सिर् अक्बर् इति दारिशुकुहेन कृतस्य उपनिषदाम् अनुवादस्य नाम सिर् अक्बर्। तन्माध्यमेन सर्वस्मिन्नपि विश्वे अस्माकं ज्ञानपरम्परा गता। अर्थात् प्रत्यक्षं संस्कृतमाध्यमेन न गतं। पञ्चतन्त्रादपि पूर्वं, इस्लामतः पूर्वमपि बहूनि पुस्तकानि तत्र अनुदितानि आसन्, गतानि आसन्। पञ्चतन्त्रस्य विश्वयात्रा प्रसिद्धा एव। पञ्चतन्त्रस्य सर्वत्रापि विश्वे पारसीक, तदा पहलवी भाषा आसीत्, पहलवी माध्यमेन अनूद्य एव अरबी इत्यादि भाषा, सीरियन् अरबी भाषा माध्यमेन पुनः पारसीकभाषायाम् आगतं। सम्पूर्णेऽपि विश्वे यत्रापि पशुकथा विद्यते तत् सा पशुकथा अधमर्णा विद्यते पञ्चतन्त्रस्य। तत् पञ्चतन्त्रमपि गतं पारसीकमाध्यमेन। मध्यकाले यदा अत्र आक्रान्तारः आगताः, भवतु आगताः स्युः, परन्तु तैः अपि भूयसां पुस्तकानाम् अनुवादः कारितः। तदनुवादमाध्यमेन ते वस्तुतः आत्मानं समर्थयितुम् अनुवादं कारितवन्तः, परन्तु अप्रत्यक्षतः परोक्षतः अस्माकं ज्ञानपरम्परा सम्पूर्णेऽपि विश्वे तस्य ध्वजा अदोधूयत। संस्कृतपारसीकभाषयोः मध्यगतः यः सम्बन्धः अस्ति सः देशद्वयगतसम्बन्धं वस्तुतः इतोपि दृढं कुर्यात् इति अहं तावत् तत्र इच्छन् अत्र भवन्तं पुनरपि धन्यवादैः वचनैः सभाजयामि। धन्यवादाः यदहम् अत्र आकारितः, विशिष्य भवते अथ च सर्वेभ्योऽपि वार्तावली दर्शकेभ्यः। ये क्या है? असली नोट? ब्रो, ये फटा है। सुन, कते फटे या पुराने नोट को बैंक ब्रांच में एक्सचेंज कर सकते हैं। वाओ, नया नोट मिलेगा? हाँ, जिससे तू हमें पिज्जा पार्टी देगा।
RBI कहता है स्मार्ट बनो, कूल रहो। एक प्रकार से पीएम जय अब गरीबों की जय बन गई है। देश हो रहा है आयुष्मान, मुफ्त उपचार मिल रहा, अब कोई लाचार ना रहा, जन जन का हो रहा कल्याण। गरीबों की शान ये है स्वास्थ्य का वरदान। आयुष्मान आयुष्मान देश हो रहा आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना के तहत करोड़ों लोग बने हैं 5 लाख रुपए के मुफ्त इलाज के हकदार। तो आप भी आज ही आयुष्मान ऐप डाउनलोड करें और आयुष्मान कार्ड बनाएं। अधिक जानकारी के लिए 14555 पर कॉल करें। पढ़ता है, खेलता है, झूलता उछलता है, दौड़ता कभी कभी दौड़ कराता है, आगे आगे बढ़ता है इंडिया, अमूल दूध पीता है इंडिया। गोल्डी छोले मसाले, जहाँ जाए रिश्ते बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। संस्कृत स्नेहेन संवलिताः समीक्षकाः वार्तावल्याः अग्रिमः प्रभागः संस्कृत्या समं संगीतस्य अनन्यं सम्बन्धं प्रकाशयति। दर्शकाः अवगताः एव स्युः भवन्तः यद् वयं साम्प्रतं संस्कृतसङ्गीतनिर्झरीक्रमस्य प्रसारणं स्मारयामः। शृण्वन्तु साम्प्रतं सुमधुरस्वरसमन्वितां संस्कृतसङ्गीतनिर्झरीम्। यथेमेद्या वा पृथिवी सद्यः परेति सूर्यः, एवापर्येमिते मनो, यथा माङ्गामिन्यसो, यथा मन्नापका असः, यथा वृक्षं रिपुजा समन्तं परिषस्वजे, एवापरिष्वजस्व मां, यथा माङ्गामिन्यसो, यथा मन्नापका असः, यथा सुपर्णः प्रपतन् पक्षौ निहन्ति भूम्याम्, एवानिहन्मि ते मनो, यथा माङ्गामिन्यसो, यथा मन्नापका असः। दर्शकाः, संस्कृत जगता संबद्धं किमपि विशिष्टं द्रष्टुकामाः अपि भवन्तः अधो लिखितेषु संकेतस्थलेषु अवश्यं सूचयन्तु। तावत् संस्कृतं संरक्षन्तु, संस्कृतज्ञानिनः संवर्धयन्तु, यतोहि विप्रो वृक्षस्तस्य मूलञ्च सन्ध्या, वेदाशाखा धर्म कर्माणि पत्रम्। तस्मान्मूलं यत् नतो रक्षणीयं, छिन्ने मूले नैव शाखा न पत्रम्। यथेमेद्या वा पृथिवी सद्यः परेति सूर्यः, एवापर्येमिते मनो, यथा माङ्गामिन्यसो, यथा मन्नापका असः, यथा माङ्गामिन्यसो, यथा मन्नापका